शंकराचार्य वैद्याय यतिराजाय ते नमः शिवशक्तियायुक्तो यति भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलस्पन्दितुमपि अतस्त्वामाराध्यां हरिहर विरिञ्चादिभिरपि प्रणन्तुं स्तोतुं वा कथमकृतपुण्यः प्रभवति पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम् संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम् संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम् संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम् वन्दे संस्कृतमातरम् प्रणम्य पार्वतीकान्तं तत्पुत्रं जगणेश्वरं सौन्दर्यलहरीं वक्षे नानागमसमाहृतां सर्वेषां सस्नेह नमस्कारः सौन्दर्यलहर्याः श्लोकार्थविचारसत्रं प्रति स्वागतं च गतवर्गे वयं नवमस्य श्लोकस्य विषये एव चिन्तनं कृतवन्तः अद्य वयं दशमस्य श्लोकस्य अर्थचिन्तनं कुर्मः अस्तु दशमः श्लोकः इदानीं भवन्तः प्रदर्शके पश्यन्ति सुधाधारासारैश्चरणयुगलान्तर्विगलितैः प्रपञ्चं सिञ्चन्ति पुनरपि रसामुनाय महस अवाप्य स्वां भूमिं भुजगनिभमध्युष्टवलयम् स्वमात्मानं कृत्वा सोपिशिकुलकुण्डे कुहरिणी एवं श्लोकः स्वमात्मानं कृत्वा सोपिशिकुलकुण्डे कुहरिणी अस्तु एवं श्लोकः अस्ति वयं श्लोकं प्रति गच्छामः अत्र श्लोकस्य प्रथमं पदं किमस्ति सुधाधारासारैः इति एकं पदं प्रथमं पदं तृतीया विभक्ति बहुवचनान्तं पदम् सारः इति पुल्लिङ्गशब्दः अस्ति सारैः इति तृतीया विभक्ति बहुवचनं यदा रामेण रामाभ्यां रामैः तद् सुधायाः धारणाम् आसारैः एवम् पश्यामः सुधायाः सुधा नाम अमृतम् इति वयं जानीमः अत्र सुधा इति स्त्रीलिङ्गशब्दः अतः सुधायाः नाम अमृतस्य धाराणाम्
आसारैः इति अत्र धाराणाम् आसारैः तत्र संपातैः संपातम् संपादन नाम आर्जनम् इत्येव अर्थः अस्ति आर्जनैः अत्र सारशब्दः एव धारा संपात वचन इति अत्र सारशब्दस्य अर्थः एव धारा शब्दस्य अपि अथवा धारा शब्दस्य सारशब्दस्य च अर्थः समानः अस्ति तयोः भेदः नास्ति इति वदति धाराशब्दसाहचर्यात् आसारशब्दः संपातमात्रवचन अत्र आसारशब्दः सारशब्दः न आसारशब्दः आसारः इत्येव अस्ति आसारैः अत्र किं वदति इत्युक्ते धाराशब्दस्य तदा आसारशब्दस्य च अर्थे भेदः नास्ति इत्युक्ते द्वावपि शब्दौ समान अर्थकौ स्तः इति तस्य आशयः अथवा शब्दद्वयस्य अपि अत्र अर्थः समानः एव अस्ति पुनः तस्विषये एव वदति धाराशब्दसाहचर्यात् धाराशब्दस्य साहचर्यात् आसारशब्दः संपातमात्रवचन इति संपातमात्रवचन इति न पौनरुक्तिम् अत्र पुनरुक्तिदोषः नास्ति इति वदति इत्युक्ते समान अर्थे पदद्वयं वयं वदामः तत्र पुनरुक्तिदोषः उक्तस्य एव पुनः कथनम् इति कश्चन दोषः अस्ति तादृशदोषः अत्र नास्ति इति स्पष्टं करोति अतः अमृतस्य सम्पातैः इत्येव सुधाधारासारैः अत्र सुधाधारासारैः इति एकं पदमस्ति किल तस्य अर्थः अमृतस्य सम्पातैः इत्यस्ति पुनः अपि तस्य व्याख्यानं करोति विकल्पेन करोति यद्वा सुधाया आधारभूता आसारा सुधायाः आधारभूताः आसाराः धारा सम्पाताः तैः इत्यर्थः पश्यतु सुधायाः आधारभूताः सम्पाताः इत्यर्थे सम्पाताः किं भवति सुधाधारसाराः इति भवति किन्तु तैः इत्यर्थे सुधाधारासारैः इति भवति एवं द्विविधं तस्य उत्पत्तिम् अथवा विग्रहं कर्तुं शक्नोति इति वदति तस्य समस्तपदस्य विग्रहम् एवं द्विविधं वयं कर्तुं शक्नुमः इति आचार्यः वदति पुनः अग्रिमपदं चरणयुगलान्तर्विगलितैः चरणयुगलान्तर्विगलितैः अस्तु पश्यामः कथं तस्य विग्रहं करोति इति चरणयुगलस्य चरणयुगलं नाम पादयुगलं पादद्वयम् इति अर्थः युगलशब्दः अत्र संज्ञां सूचयति द्वयमिति संज्ञां सूचयति अथवा द्वे इति संख्यां सूचयति
अस्तु युगलम युग्मम द्वयम् सर्व संज्ञा सूचकम् एव चरणयुगलस्य पादद्वयस्य पादारविन्द द्वितयस्य समानार्थः पादारविन्दं नाम पादकमलं पादकमलस्य द्वयस्य अथवा द्वितयस्य अन्तर्विगलितैः अन्तः विगलितैः अन्तर्विगलितैः अर्थात् मध्यप्रदेशात् स्रवद्भिः स्रवति नाम मलयाळे श्रविक्कुन्न ഒഴുകുന്ന ഒലിക്കുന്ന സത്തദേവ ഉത്തമം മലയാളം ഒലിക്കുന്ന ശ്രവിക്കുന്ന കുതഹ പാദകമലസ്യ അഥവാ പാദകമലയോ മധ്യപ്രദേശ സ്രവദ്ഭി इति अस्माभिः ज्ञातव्यम् किं श्रवति तत्रैव सुधाधारासारैः देवियुडे पादकमलങ്ങളിൽ നിന്നും ഒഴുകുന്ന അമൃതധാര तत्र धाराशब्दस्य अन्यरीत्या व्याख्यानं कर्तुम् इच्छामि अहम् तत्र जलधारा इत्यस्ति किल धारावत् प्रवाहः नाम किमस्ति कदापि तस्य विच्छेदः नास्ति एवं तस्य प्रवाहः भवति अथवा तस्य स्रवः भवति इति वयम् अवगच्छामः धारावत् स्रवः इति यदा वयं शिवमन्दिरं गत्वा जलधारां कुर्मः किल तदपि एवमेव जलस्य धारां करोति यदा तस्य समाप्तिः भवति तावत्पर्यन्तं तस्य जलस्य विच्छेदः एव नास्ति तद्वत् अमृतस्य धारा कुतः स्रवति देव्याः पादकमलयोः स्रवति इति नाम चरणयुगलान्तर्विगलितैः पादकमलद्वयस्य मध्यप्रदेशात् स्रवति इति वयम् अवगच्छामः अस्तु प्रपञ्चम् अग्रिमपदमस्ति प्रपञ्चमिति प्रपञ्चः इति पुल्लिङ्गशब्दः अस्ति अत्र द्वितीया विभक्ति एकवचनरूपं प्रपञ्चम् द्विसप्तति सहस्र संख्या संख्याका ओ संख्याक नाडी मार्गम् अत्र प्रपंच शब्दस्य अर्थः भिन्नः यदा पूर्वं वयं प्रपंचमिति वदामः जगत् इति सर्वं स्वीकुर्मः अत्र प्रपंचमिति शब्देन द्विसप्तति सहस्र संख्या संख्यात्मकं नाडी मार्गम् इति वयम् अवगच्छामः संख्याक नाडी मार्गम् पूर्वतनश्लोके वयं पठितवन्तः तत्रापि 22,000 नाडी विषये वदति तत्र वृष्टिं करोति अमृतवृष्टिं करोति तेन तत्र द्रावयति इति सर्वं वयं पठितवन्तः अत्रापि प्रपञ्च प्रपञ्चमिति पदेन तं नाडीसमूहमेव उद्दिश्यते तस्य संख्यां वयं न विस्मरामः द्विसप्ततिसहस्रम् अस्तु अग्रे गच्छामः इत्युक्ते अस्माकं शरीरे अपि तावन्त्यः
नाड्यः सन्ति इति वयम् अवगच्छामः। अत्र सा प्रपञ्चमिति शब्देन नाडी सूचयति एताः नाट्यः साधकानां शरीरे एव अस्ति। साधकस्य अथवा भक्तस्य एव भवति। अस्तु, प्रपञ्चं सिञ्चन्ति इति, सिञ्चति इति क्रियापदं नाम सिञ्चति इति क्रियापदस्य कः अर्थः? अम्बा सस्यं जलेन सिञ्चति, कः अर्थः? अम्मा चेडिये वेल्लं कोण्ड ननयक्कुन्नु, सिञ्चति इति क्रियापदस्य ननयक्कुन्नु इत्यर्थः मलयाळे। अत्र सिञ्चयन्ति इत्यस्ति, अत्र प्रत्ययः अस्ति, शत्रुप्रत्ययः इति वयं वदामः। शत्रुप्रत्ययान्तं स्त्रीलिङ्गपदमस्ति सिञ्चयन्ति इति, प्रथमाविभक्ति एकवचनरूपम्। एतस्य शब्दस्य विभक्तिरूपाणि ईकारान्तस्त्रीलिङ्गशब्दवदेव भवति। सिञ्चयन्ति, सिञ्चयन्त्यौ, सिञ्चयन्त्यः, एवं रूपाणि अग्रे भवति। अर्थात् प्रसङ्ग कण्टिन्यूस्, तस्मिन् अर्थे वयं शत्रुप्रत्ययस्य प्रयोगं कर्तुं शक्नुमः विशेषणत्वेन। अत्र ननच्चुकोण्डिरिक्कुन्नवळे, अलगे ननच्चुकोण्डिरिक्कुन्नवळ् इत्यर्थः अस्ति। कस्य अथवा कस्य सिञ्चनं कुर्वती अस्ति, तत्रैव प्रपञ्चस्य सिञ्चनं कुर्वती अस्ति। प्रपञ्चस्य नाम द्विसप्ततिसंज्ञात्मकं नाडीमार्ग, संज्ञात्मकस्य नाडीमार्गस्य सिञ्चनं कुर्वती अस्ति अथवा सिञ्चनं कुर्वती इति तस्य अर्थः भवति। पुनः अपि पुनरपि, पुनः अपि पुनरपि, अर्थात् सेचनस्य अनन्तरम् अपि, यदि एवं प्रपञ्चस्य सेचनं करोति तस्य अनन्तरमपि, रसाम्नाय महसः, रसाम्नाय महसः, चन्द्रसकाशात्, चन्द्रसकाशात् अत्र अहसः रसाम्नाय महसः इति अस्ति किल, अतः चन्द्रसकाशात् रसाम्नाय महशब्दो यामलेषु कलनिधौ प्रसिद्धा, रसस्य सुधायाः आम्नायः गुणानाम् आधिक्यमिति यावत्। अत्र किं वदति इत्युक्ते, रसाम्नाय महशब्दः यामलेषु नाम यामलग्रन्थेषु इत्युक्ते तान्त्रिकग्रन्थेषु, यामलं भिन्नभिन्नरीत्या अस्ति, आरम्भकाले रुद्रयामलमेव आसीत्, पुनः विष्णुयामलम् अभवत्, शक्तिसम्बन्धं यामलग्रन्थाः अपि सन्ति। अतः यामलेषु, यामलं नामकेषु तान्त्रिकग्रन्थेषु रसाम्नाय महसः अथवा रसाम्नाय महः इति शब्दः कलानिधौ प्रसिद्धः। कलानिधौ अथवा कलानिधिः कः अस्ति? चन्द्रः अस्ति।
अतः चंद्र साकाशात् इति उक्तमस्ति अत्र चंद्रनिल निन्नुम् इति स्यात् पुनः पुनः भी वदति रसस्य अत्र रसशब्देन सुधा शब्दः एव उद्दिश्यते रसस्य सुधायाः आम्नायः गुण आम्नायः इति शब्दस्य गुणानां आधिक्यम् इति तस्य अमृतस्य यः गुणः अस्ति तस्य गुणस्य आधिक्यम् इति अस्तु तदात्मकं महः कांतिः यस्य पश्यतु तदात्मकं महः कांतिः महः इत्यस्य अत्र कांतिः इत्यर्थः स्यात् कांतिः नाम शोभा आभा यस्य यस्य भवति सः रसाम्नाय महा महाः इति व्युत्पत्तेः एवं पदव्युत्पत्तिः अस्ति इति वदति पुनः अवाप्य तत्र प्राप्य प्रापिच्चिट् इति मलयाळे वयं वदामः एत्तियट् स्वाम स्वकीयाम इत्यर्थः स्वाम स्वकीयाम अत्र द्वितीया विभक्त्यन्तं पदमस्ति पुनः भूमिं अत्र भूमि शब्देन आधारचक्रम इति ज्ञातव्यम् भूमिं नाम आधारचक्रम् आधारचक्रम् इत्युक्ते मूलाधारम् भुजगनिभम् भुजगनिभम् नाम सर्पसदृशम् सर्पसदृशम् पुनः अद्युष्टवलयम् तत्र अधिष्ठित कुण्डलनात् कुण्डलिनी विशेषम् अधिष्ठित कुण्डलिनी विशेषम् इति स्यात् अथवा कुण्डल कुण्डलना विशेषम् इति अवगच्छतु अद्युष्टवलयं नाम अत्र अर्थचिन्तने एवम् इदानीं पदस्य अर्थमेव चिन्तयामः अद्युष्टवलयं नाम अधिष्ठितकुण्डलनाविशेषम् अथवा कुण्डलिनीविशेषम् इति चिन्तयामः पुनः स्वम् इति पदं तत्र निजं निजः नाम स्वकीयः इत्येव अर्थः इपो इदानीं किं वदामः निजकार्ये मम कार्ये इत्यर्थः तत्र निजशब्द निजकार्ये इत्यस्य मम कार्ये मदीये कार्ये निजशब्दस्य तदा एव अतः स्वमिति पदस्य अत्र निज इत्यर्थः तत्र मत्सम्बन्धम् इति अर्थः भवति यदा अस्मशब्दस्य रूपाणाम् एव अत्र सम्बन्धः भवति स्वम् आत्मानं निजम् आत्मानं मम आत्मानं स्वात्मानं स्वमात्मानम् इत्येव वयं वदामः किल श्लोकेऽपि अतः निजात्मानम् इति अर्थः मम आत्मानम् इति अर्थः भवति
पुनः आत्मानं कृत्वा अर्थात आत्मानं धृत्वा धृत्वा नाम धरिच्चिट्ट आत्मानं इत्युक्ते वयं जानीमः आत्मा शब्दस्य द्वितीया विभक्ति नकारान्तः पुल्लिङ्गः आत्मन् शब्दः प्रथमा विभक्ति एकवचन रूपम् आत्मा इति भवति द्वितीया विभक्ति एकवचन रूपम् आत्मानम् इति भवति अतः आत्मानं कृत्वा अथवा आत्मानं धृत्वा स्वस्वरूपम् अवलम्ब्य पश्यतु अत्र स्वं आत्मानं कृत्वा स्वमात्मानं कृत्वा इति श्लोके तस्य अर्थः कः अस्ति स्वस्वरूपम् अवलम्ब्य तर्हि अत्र आत्मानम् इति पदस्य स्वरूपम् इत्यर्थः स्वरूपं कृत्वा स्वस्वरूपम् अवलम्ब्य अथवा उषित्वा स्वपिषि निद्रासि निद्रां करोषि निद्रासि निद्रां करोति अत्र मध्यमपुरुषे प्रयोगः त्वम् इति कर्तृपदमस्ति अतः अत्र स्वपिषि इति क्रियापदम् पुनः कुलकुण्डे कुलकुण्डे कुः पृथ्वीतत्त्वं लीयते यत्र तद् कुलम् आधारचक्रं महीं मूलाधारे पूर्वतनश्लोकं वयं स्मरामः अतः पृथ्वीतत्त्वं यत्र अस्ति यत्र यत्र लीनमस्ति तद् आधारचक्रे एव अतः कुलकुण्डे इत्यस्य आधारचक्रे इत्येव अर्थः अस्ति तम् अर्थं प्रति एव वयम् इदानीं गच्छामः तत् कुलम् आधारचक्रं लक्षणया सुषुम्नामार्गः कुलमित्युच्यते पूर्वमेव वयं पूर्वतनश्लोके एव वयं दृष्टवन्तः कुलशब्दस्य सुषुम्नामार्गं कुलमित्यस्य सुषुम्नामार्गमित्यर्थः अतः सुषुम्नामार्गः कुलमित्युच्यते अतः सुषुम्नामार्गः एव कुलमिति वदति इत्यर्थः अतः एव कौलाः अथवा कौलाः कुलपूजकाः कौलाः नाम कुलपूजकाः आधारसेवकाः इति कौलत्वं तेषामिति रहस्यम् अत्र किं वदति इत्युक्ते कुलकुण्डे इति प्रयोगेण तत्र उद्दिष्टं तु आधारचक्रे इत्यस्ति तदा अत्र स्पष्टं करोति पुनः लक्षणानुसारं लक्षणया सुषुम्नामार्गः अस्ति कुलमिति अतः एव एतस्य साधनां ये कुर्वन्ति तत्र कौलाः इति वदन्ति कौलन्मारे मलयाळे वयं वदामः चेत् कौलन्मारे तेषां मार्गं कौलमार्गम् इति सर्वं वयं वदामः अतः एव कौलाः अथवा कुलपूजकाः कुलपूजकाः पूजकाः नाम कुलस्य पूजकाः इत्यर्थे कुलपूजकाः इति वक्तुं शक्नुमः पूजकः नाम अर्चकः इत्यर्थः पूजादि पोटि इति सर्वं वयं वदामः किल पूजां यः करोति सः इत्यर्थः पूजादि अथवा पूजकः इति शब्दस्य पूजां करोति इत्यर्थः
पुनः आधार सेवकाः इति तौलत्वं तेषां इति रहस्यम् इत्युक्ते एतस्य मूलाधारस्य अथवा अत्र उक्तमस्ति किल कुलकुण्डे इति शब्दस्य चिन्तनं वयं कुर्मः तस्य सेवकाः एव अत्र कुलपूजकाः पूजकाः इति उक्तमस्ति तेषामेव एक आधारसेवकाः इति विशेषणम् एवं कौलत्वं तेषाम् अस्ति इति रहस्यम् एतादृशसाधनां ये कुर्वन्ति तेषामेव कौलत्वम् अथवा ते एव कौलाः इति अस्माभिः ज्ञातव्यम् इति वदति पश्यामः अग्रे एतद् रहस्यं कार्यमस्ति भवन्तः परस्यं न कुर्वन्तु यदा पूर्वमुक्तं तदा एव पुनः एतदुत्तरत्र प्रस्फोर्यते कुलमार्गस्य सुषुम्नायाः मूले यद् कुण्डं कमलकन्दाकारम् आधारकन्दं तस्मिन् कुहरिणी कमलकन्दभ्यस्थितछिद्रतुल्यं छिद्रं यस्य तुल्यं छिद्रं यस्य कुण्डस्य तत्तथोक्तम् आधारकन्दम् अध्यस्थितसुषिरमध्ये विसतन्तुनिभा तत्र कुण्डलिनीशक्तिः वर्तत इति तात्पर्यं वर्तते इति तात्पर्यम् अर्थात् अत्र कुण्डलिनीशक्तेः स्थानं वदति मूलाधारे कुत्र अस्ति एषा शक्तिः अर्थात् अत्र किं वदति इति वयं पश्यामः भगवत्याः निद्रास्थानं कुत्र इति स्पष्टीकरोतु भगवत्याः यदस्याः भगवत्याः कुण्डलिनीशक्त्याः निद्रास्थानं मूलाधारमेव अस्ति किन्तु मूलाधारे कुत्र अस्ति इति ततोपि स्पष्टं वदति कुलकुण्डे कुहरिणी इति उक्तमस्ति किल अतः तस्यैव स्थानं वदति इत्युक्ते मूलाधारे इत्युक्ते तत्रापि एकं स्थानम् अस्ति इति यथा श्रीचक्रस्य अपि सर्वेषु भागेषु देवी न भवति तस्याः स्थानमस्ति केन्द्रमस्ति तत् केन्द्रे एव सा शक्तिः वासं करोति अथवा विहारं करोति अन्यस्थानेषु अन्ये परिवारदेवाः अन्येषां विन्यासः भवति किन्तु देव्याः यद् स्थानमस्ति केन्द्रमस्ति तत्र एव तस्य किं वदामः स्थितिः अस्ति अतः मूलाधारे अपि भगवत्याः एकं स्थानमस्ति तत् स्थाने सा किं करोति निद्रां करोति अथवा निद्रां करोति इति एव अस्य तात्पर्यमस्ति किन्तु पूर्वतनश्लोके सहस्रारपद्मे आसीत् अतः यदि सहस्रारं गच्छति पुनः अपि निद्राकरणसमये सा कुत्र आगच्छति मूलाधारम् आगच्छति इति कथनस्य आशयः तद् विशेषमेव अत्र वदति यदा एषा शक्तिः सहस्रारं प्रविशति सुधासाराभिवर्षिणी भविष्यति अथवा सा तत्र तादृशम् अमृतवृष्टिं करोति
यत् एतद् अत्र विशेषयुक्तम् एकं कार्यमस्ति यदा अस्माकमपि प्रादृकृत्यं भवति किल तत्रापि यदा वयं शय्यातः पर्यङ्गातः उत्थानं कुर्मः झटिति उत्थातव्यम् इति अस्ति किञ्चित् समयं तत्र सुखासने वा पद्मासने वा उपविश्य किञ्चित् ध्यानादिकं करणीयमस्ति तदनन्तरमेव भूवन्दनं तदनन्तरमेव प्रातृकृत्यं वयं कुर्मः शौचादिकं कुर्मः यदा भूमिवन्दनस्य कार्यक्रमः अस्ति तावत्पर्यन्तम् एतादृशसमयाचारमेव वयं कुर्मः मानसपूजा आन्तरिकपूजां वयं कुर्मः यदा गुरोः आज्ञानुसारं वयं कुर्मः तत्रापि समानम् एकसन्दर्भम् अस्ति यदा गुरोः पादकमलतः अमृतधारा भवति तया अमृतधारया यः साधकः अस्ति यः शिष्यः अस्ति तस्य अभिषेचनं भवति तदा सः शुद्धः भवति पुनः मानसिकपूजा करणीया अस्ति यदानुसारम् अङ्गुष्ठादिकरन्यासं हृदयादि षडङ्गन्यासं सर्वं कृत्वा तस्य ध्यानं कृत्वा एव पुनः एकस्य दिनस्य प्रारम्भः इति अस्ति समानं भावना अत्रापि अस्ति एवं क्रमः अस्ति तत्र अहं तद् स्मृतवान् एवम् अग्रे गच्छामः अस्तु इदानीं यद् पठितमस्ति तस्य विषये एकवारमपि वयं चिन्तयामः अत्र कुलमार्गस्य सुषुम्नायाः कुलमार्गं नाम सुषुम्ना इति सुषुम्नामार्गमिति वयं ज्ञातवन्तः अतः कुलमार्गस्य इत्यस्य सुषुम्नायाः अथवा सुषुम्नामार्गस्य इत्यर्थः अत्र सुषुम्नायाः मूले नाम अधोभागे अत्यन्तम् अधोभागे यदा वृक्षस्य मूलम् इति वयं वदामः किल तद्वत् सुषुम्नायाः सुषुम्नानाड्याः अधोभागे अवगतम् सुषुम्नायाः ऊर्ध्वभागे एव सहस्रारमस्ति अतः आधारचक्रं तु सुषुम्नायाः अधोभागे अस्ति मूलभागे अस्ति इत्यर्थः अत्र मूलशब्दस्य यदा वृषस्य मूलमिति वयं वदामः तदा सुषुम्नायाः मूलम् वृषस्य मूलं कुत्र अस्ति वृषस्य उपरि अस्ति वा अधः अस्ति वा अधः अस्ति अतः तत्स्थानं ज्ञातव्यं यदा वृषस्य मूलमिति उक्तमिति कारणेन सुषुम्नायाः वेरस्ति इति न ततः स्थानस्य चयनं वयं कुर्मः स्थानमेव स्वीकुर्मः यदा वृषस्य अधः एव मूलमस्ति अतः सुषुम्नामार्गस्य अधः एव यद् कुण्डं तस्य अधः यद् कुण्डमस्ति कुण्डं नाम सुषिरम् इत्यर्थे स्यात् अत्र कुण्डमित्यस्य अत्र कमलकन्दाकारं कमलकन्दस्य आकारसदृशम् आधारकन्दं तस्मिन् कुहरिणी तस्मिन् कुहरिणी अर्थात् कमलकन्द कमलकन्दध्यस्थितछिद्रतुल्यं कमलकन्दमध्यस्थितछिद्रतुल्यम् ओ एवम् अस्ति आम् तदेव स्यात् तर्हि अत्र मुद्रणदोषः इति चिन्तयामि तत्र रेखा पूर्णं नास्ति अतः अहं भगारमिति चिन्तितवान् सत्यं महोदयेन उक्तवदेव अर्थः भवति अहमपि अत्र चिन्तयन् एव आसम् कथमेवम् अर्थः भवति
कमलकंदम कंद मध्यस्थित चिद्रतुल्यम कमलकंदस्य मध्ये स्थित चिद्रतुल्यम चिद्र तत्र सुषीरम इत्येव अर्थः भवति यस्य कुण्डस्य तादृशं सुषीरं यस्य कुण्डस्य भवति तस्य कुण्डस्य इत्यर्थे एव अत्र कुलकुण्डे इति प्रयोगः अतः आधारकन्द मध्ये स्थित सुषीर मध्ये इत्युक्ते मूलाधारकन्दस्य मध्ये स्थित सुषीर मध्ये तत्र किमस्ति आधारचक्रं वयं चिन्तयामः तद् कथं भवति ह्यः अहम् उक्तवान् वा शा शा सा इति चतुर्दलयुक्तं कमलपुष्पं तस्य कन्दं तस्य मध्ये विद्यमानं सुषीरं तस्य सुषीरस्य मध्ये विसतन्तु निभा तत्र कुण्डलिनी शक्तिः वर्तते अत्र कश्चन संशयः विसतन्तु इति किं तद् द्रष्टव्यं भवति ललितासहस्रनामे अपि तादृशपदम् अहं श्रुतवान् विसतन्तु कनीयसि सत्यं विसतन्तु तुल्य तनुः अस्याः अस्ति इति अर्थः सत्यम् अत्र विसुतन्तु निभा इति अस्ति विसतन्तु नाम किं तन्न जाने वदिष्यामि अहम् एकवारं दृष्ट्वा वदिष्यामि आम् अस्तु एतस्य समान अर्थे स्यात् इति अहं चिन्तयामि विस्तृतं तु निभा इति पश्यामः श्वः एकवारं पश्यामः तस्मिन् एव कुण्डलिनीशक्तिः वर्तते तस्य स्थानं तत्र अस्ति तदपि वयम् अवगच्छामः निद्रास्थानं कुत्र अस्ति इति वदति इत्युक्ते देवी एषा शक्तिः यदा निद्रां कर्तुम् इच्छति तदानीं तत्स्थानं प्राप्नोति यदा तदर्थं गच्छति तस्मिन् समये सा किं किं करोति इत्येव अनेन श्लोकेन आचार्यः वदति तस्य प्रतिगमनसमये सा साधकस्य शरीरे विद्यमानानां द्विसप्ततिसहस्रनाडीनां किं वदामः सिञ्चनं कृत्वा एव कैः सिञ्चनं करोति तत्रैव तस्याः पादकमलद्वयस्य मध्यभागात् किं धारावद् किं स्रवति अमृतधारा भवति किल यदा सुधाधारा सारैः इति पूर्वपदं यदा श्लोकस्य प्रथमं पदं तादृश अमृतधारया साधकानां नाडीनां सिमेसन्दु इत्यस्य तामरनूल् एव अर्थः तर्हि निभा इति शब्दस्य कः अर्थः इति पश्यतु एकवारं निभा सादृशम् ओ एवमेव अस्ति ओ हो हो तत् सुषिरे तामरनूल इव कुण्डलिनीशक्ति वर्तते इति भवति यदा अहं मम एकं विचारमत्र वदामि यदि कमलपुष्पस्य मध्ये
त्रिकोणमिव एकमस्ति तस्य आकारः मण्डलाकारः भवति किन्तु किञ्चित् पश्यामः तस्य त्रिकोणवदेव अन्तः गच्छति तस्य उपरि लघु लघु सुषिरं सुषिराणि सन्ति तस्य तत्र किमस्ति पीतवर्णे किमपि अस्ति यदि वयं तत्र तदे पुष्पतः निष्कास्य तत्र मर्दनं कुर्मः तत् सुषिरात् किमपि बहिः आगच्छति प्रतिसुषिरतः किमपि एक पीतवर्णयुक्तम् एकं बहिः आगच्छति अतः तादृशं चिन्तनं स्यात् अत्र इति अहं चिन्तयामि इत्युक्ते इतः परं किं चिन्तनीयं यदि एकं कमलपुष्पं पश्यामः तस्य अत्यन्तं मध्ये यद् सुषिरमस्ति तादृशमेककमलपुष्पम् अस्माकमपि शरीरे गुदस्य अधोभागे अथवा लिङ्गात् अधोभागे इति वक्तुं न शक्नुमः कारणं तत्रैव स्वाधिष्ठानमस्ति लिङ्गमूलस्थपद्मे इति एव वदति बभमयरलयुक्तं लिङ्गमूलस्थपद्मे इति तत्र ध्याने वदति अतः तदा न यदा लिङ्गमस्ति तस्मात् अङ्गुलीद्वयम् उपरि अङ्गुलीद्वयम् अधः तत्स्थानमेव मूलाधारम् इति तत्र एतादृशमेकपद्मं कमलमस्ति इति वयं चिन्तयामः पश्यतु अत्र अस्माकं भावना एव अस्ति तादृशं शरीरे अस्ति वा इति न जानामि किन्तु अस्माकं भावना तादृशमेकस्थानमस्ति तत्र एव आधारं चक्रमस्ति सर्वेषामपि आधारभूतं यद् चक्रमस्ति तद् तत्रैव अस्ति तच्चक्रं नास्ति चेत् किमपि कार्यं न चलति अथवा तस्य तावत् प्राधान्यमस्ति अतः एव आधारचक्रम् अतः तच्चक्रस्य भावनां वयं कुर्मः तत्र यदा कमलपुष्पस्य अन्तः यद् अस्ति तद्वदेकमस्ति तत्र अनेकानि सुषिराणि सन्ति तत्र अत्यन्तं मध्ये विद्यमानं सुषिरं यदस्ति तस्य अन्तः विषतन्तुनिभा इव कुण्डलिनीशक्तिः वर्तते इति वयम् अवगच्छामः एतस्य श्लोकस्य आशयः सः एव अस्ति अन्यदेकमपि अवगन्तव्यम् अस्माभिः अनेन श्लोकेन यद् स्थानं वदति तदेव स्थानं भगवत्याः निद्रास्थानम् वयं यस्याः भगवत्याः पूजनं कुर्मः तत्स्थानं तत्र अस्ति यदि आवाहनं वयं कुर्मः तदा एव किल यदा आह्वानं करोति तदानीं मूलाधारं परितः एव पुष्पाणि स्वीकृत्य आह्वानं करोति एहेहि इदानीं दुर्गा अस्ति चेत् दुर्गामूर्तिदेवता आगच्छ आगच्छ आवाहयामि स्वाहा पुनः यदा उपरि उपरि नयति तदानीम् ओंकारम् उक्त्वा उपरि आनयति पुनः यदि हृदयस्थानम् आगच्छति तत्र उपचारमन्त्रं वदति पुनः मूलमन्त्रं वदति पुनः एवं कृत्वा श्वासरूपेण हस्ते स्वीकरोति पुनः बिम्बहृदये योजयति सत्यम् अत्र अहं केवलम् उक्तवान् इत्येव अत्र यद् वदति तत्सर्वं रहस्यमेव परस्यं किमपि नास्ति एवम् आवाहनम् इति क्रमः अस्ति तत्र सा तत्रापि आचार्यः यदा यः अर्चकः अस्ति सः तस्य देहात् आवाहनं करोति यदि प्रतिष्ठायाः पूर्वं जीवकलशादिकम् अस्ति तत्र प्रपञ्चादपि आवाहनं करोति पुनः एतयोः शक्तयोः अथवा शक्ति तयोः भेदः नास्ति इति भावं कृत्वा एव पुनः तस्य पूजनादिकं भवति पुनः तत्र देवताकल्पनादिकं भवति पुनः अभिषेचनं कृत्वा तत्र बिम्बे तस्य योजनं भवति जीवकलशस्य तदा एव साफल्यमस्ति एवम् एव क्रियाः अग्रे गच्छन्ति अत्रापि तादृशं चिन्तनम्
एतद् अस्माभिः ज्ञातव्यम्। अन्यत् किमपि अत्र नास्ति। यदा पूर्वं ऊर्ध्वगमनं प्रति एव उक्तमस्ति, अत्र अधोगमनविषये वदति। अतः एव अहम् उक्तवान् सुषुम्नामार्गः इत्युक्ते केवलं गमनमार्गः इति न, आगमनमार्गः अपि अस्ति, गमनागमनमार्गः कुण्डलिनी शक्तेः इति वयम् अवगच्छामः। अस्तु, इदानीं वयम् अन्यं पश्यामः। समयः 5 निमेषः अतीतः अस्ति। अस्तु, अन्यं पश्यामः एकवारम्। हे भगवती, चरणयुगलान्तर्विगलितैः सुधाधारसारैः प्रपञ्चं सिञ्चन्ति रसाम्नाय महसः सकाशात् स्वां भूमिं पुनरपि अवाप्य भुजगनिभमद्युष्टवलयं स्वमात्मानं कृत्वा कुहरिणी कुलकुण्डे स्वपिशि। अत्र कुहरिणी इति शब्दस्य सूक्ष्मरन्ध्रयुक्ता इत्यर्थः। सूक्ष्मरन्ध्रयुक्ता कुलकुण्डे मूलाधारचक्रे स्वपिशि इत्यर्थः। तत्र अस्माकं ज्ञानार्थं कथं सा वासं करोति इति वक्तुमेव विसुतन्तु निभा इति सर्वं सूचितम् अस्ति। तद् किञ्चिदपि स्पष्टीकर्तुं, किन्तु श्लोके तस्य यद् नास्ति, किन्तु व्याख्याने तद् आगतमस्ति। अस्तु, इदानीं वयं चिन्तयामः अत्र किं वदति इत्युक्ते, भगवत्याः, हे भगवती, तव चरणयुगलतः विगलितैः अमृत धारैः अथवा अमृत धाराभिः प्रपञ्च सिञ्चनं कुर्वति रसाम्नाय महसः चन्द्रसकाशात्। चन्द्रसकाशात् इति किमर्थम् उक्तमस्ति? पूर्वतनश्लोके वयं पठितवन्तः, यदि हृदयकमले विद्यमानं सूर्यमण्डलस्य भेदं कृत्वा ब्रह्मद्वारस्य पिधानं कृत्वा तस्य उपरि विद्यमानस्य दलयुक्तपद्मस्य मध्ये विद्यमानं चन्द्रमण्डलं प्रविशति इति उक्तमस्ति। पुनः तत्र एव तस्य वासस्थानमस्ति, तत्र एव सा अमृतवृष्टिं करोति इति उक्तमस्ति किल। तत्रापि एवम् उक्तं, सातकस्य नाडीनां एतत् करोति इति पूर्वतनश्लोकस्य व्याख्यानसमये आचार्यः उक्तवान्। एवं कृत्वा पुनः सा किं करोति, निद्रां कर्तुं ततः चन्द्रमण्डलतः, अत्र रसाम्नाय महसः इत्युक्ते चन्द्रमण्डलतः, तत्र हृदयकमलमिति अनाहतचक्रस्य, अत्र सहस्रारपद्ममेव उद्दिष्टमस्ति, सहस्रारपद्मे एव अस्ति चन्द्रमण्डलम्। तत्र सहस्रारपद्मे विद्यमानात् चन्द्रमण्डलात् कुत्र आगच्छति? निद्रार्थं मूलाधारम् आगच्छति इति अर्थः भवति। अथवा ततः मूलाधारम् आगत्य तत्र तस्य यद् वासस्थानमस्ति तत् स्थानं प्रविश्य तत्र निद्रां करोति इति आशयः। एवं वयम् अवगच्छामः, अर्थः स्पष्टः इति चिन्तयामि। पुनः एतद् सर्वं मनसि
एकवारं मथनादिकं कृत्वा अर्थं भवन्तः अपि प्राप्नुवन्तु। अस्तु, वयम् अद्य समापयामः। समयः अतीतः अस्ति, दशनिमेषान् विलम्बं कृतवान्, तदर्थं क्षमां याचे। क्षमापणमन्त्रम् उक्त्वा अद्यतनवर्गं वयमत्र समापयामः। श्वः मेलिष्यामः। श्वः श्रीचक्रस्य वर्णनमस्ति अथवा श्रीचक्रस्य रचनाकार्यं वदति, कथं श्रीचक्रस्य लेखनं करणीयं, तत्र श्रीचक्रस्य के अंशाः सन्ति, तद्विषये एकं परिचायनमस्ति। किन्तु वयम् अवगच्छामः अनेन श्लोकेन यद् वदति तत्तु समयाचारस्य एव अस्ति, कौलाचारस्य नास्ति। यदि कौलाचारं करणीयम् अस्ति चेत् केवलं बिन्दोः अङ्कनं वयं यत्र कुर्मः तदनुसृत्य एव समयं कौलम् इति भवति। तदा समयसम्प्रदायः कौलसम्प्रदायः इति बिन्दुम् आश्रित्य एव तिष्ठति। तत्र यदि समयसम्प्रदायः अस्ति किमस्ति चतुर्थस्य त्रिकोणस्य उपरि, यदि कौलं भवति तस्य मध्ये इत्यस्ति। त्रिकोणमध्ये बिन्दुः यदा भवति तद् कौलं, बाह्यपूजानिमित्तम्। यदि चतुष्कस्य त्रिकोणस्य उपरि भवति बिन्दु तद् समयसम्प्रदायः इत्यपि अवगच्छामः। अतः श्वः यः श्लोकः वदति तत्तु समयसम्प्रदायस्य अस्ति, इत्युक्ते मानसिकपूजा न तु कौलपूजा इति वयम् अवगच्छामः। इदानीं वयं नेट् मध्ये सर्वं यद् श्रीचक्रं पश्यामः तद् कौलसम्प्रदायस्य अस्ति, बाह्यपूजानिमित्तमस्ति। समय यदा क्रमः अस्ति तत्र अस्माभिः किं करणीयं, तादृशं चक्रम् अस्माकं सहस्रमस्तके एव चिन्तनीयमस्ति, इत्युक्ते सहस्रारपद्मस्य स्थाने एव श्रीचक्रस्य ध्यानं करणीयमस्ति। अवगतम्? अतः तत्र यदा वयं चिन्तयामः तत्र बिन्दोः चिन्तनं कुत्र भवति, रहस्यं गुरुनिर्देशपूर्वकं कर्तव्यमेव। सत्यं सत्यम्, अहं वदामि, अहं यद् वदामि तद् प्रमाणमिति न, अहं तद्विषये मम यद् अल्पज्ञानमस्ति तदेव वदामि। तद् भवतां यद् किं वदामः निजार्थप्राप्तिनिमित्तं साहाय्यं करोति चेत् करोतु इति मम आग्रहः। इदानीं भवन्तः प्रथमस्तरे स्तोत्रं वक्तुं शक्ताः अभवन्, पुनः यदा साधनादिकमपि कर्तुं शक्ताः भवन्तु तदानीमेव एतस्य लहरीं वयम् अनुभोक्तुं शक्नुमः। कतिचन चिदानन्दलहरी इति उक्तवान् किल। अस्तु अस्तु, धन्यवादाः। यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देवी परमेशी नमोऽस्तु ते। विसर्गबिन्दुमात्राणि पदपादाक्षराणि च नूनानि च दृक्कृतानि क्षमस्व परमेश्वरी। अपराधसहस्राणि क्रियन्ते हर्निशम्मया तानि सर्वाणि मे देवी क्षमस्व परमेश्वरी। अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष महेश्वरी। स्वस्तिः प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महिं महिषाः। गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकास्ता सुखिनो भवन्तु। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। सर्वेषां शुभरात्रिः।